स्मरामि। शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषां दिव्यायुधोर्जित सुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशां। प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपां। प्रातर्भजामि भजतामभिलाषादात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः। श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठेन्नरः सर्वान् कामनावाप्नोति विष्णुलोके महीयते। प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषां दिव्यायुधोर्जित सुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशां। प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपां। प्रातर्भजामि भजतामभिलाषादात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः। श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठेन्नरः सर्वान् कामनावाप्नोति विष्णुलोके महीयते। प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषां दिव्यायुधोर्जित सुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशां। प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपां। प्रातर्भजामि भजतामभिलाषादात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः। श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठेन्नरः सर्वान् कामनावाप्नोति विष्णुलोके महीयते। प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषां दिव्यायुधोर्जित सुनीलसहस्रहस्तां। रक्तोत्पलाभचरणां भवतीं परेशां। प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपां। प्रातर्भजामि भजतामभिलाषादात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः। श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः सर्वान् कामनावाप्नोति विष्णुलोके महीयते। प्रातस्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषां दिव्यायुधोर्जितसुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशां। प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपां। प्रातर्भजामि भजतामभिलाषादात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः। श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः सर्वान् कामनावाप्नोति विष्णुलोके महीयते। प्रातस्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषां दिव्यायुधोर्जितसुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशां। प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपां। प्रातर्भजामि भजतामभिलाषादात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः। श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः सर्वान् कामनावाप्नोति विष्णुलोके महीयते। प्रातस्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषां दिव्यायुधोर्जितसुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशां। प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपाम्। प्रातर्भजामि भजतामभिलाषादात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः। श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठेन्नरः सर्वान् कामनावाप्नोति विष्णुलोके महीयते। प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषां दिव्यायुधोर्जितसुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशां। प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपां। प्रातर्भजामि भजतामभिलाषादात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः। श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठेन्नरः सर्वान् कामनावाप्नोति विष्णुलोके महीयते। प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषां दिव्यायुधोर्जितसुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशां। प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपां। प्रातर्भजामि भजतामभिलाषादात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः। श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठेन्नरः सर्वान् कामनावाप्नोति विष्णुलोके महीयते। प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषां दिव्यायुधोर्जितसुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशां। प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपां। प्रातर्भजामि भजतामभिलाषादात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः। श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठेन्नरः। सर्वान् कामनावाप्नोति विष्णुलोके महीयते। प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषां दिव्यायुधोर्जितसुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशां। प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपां। प्रातर्भजामि भजतामभिलाषादात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः। श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठेन्नरः। सर्वान् कामनावाप्नोति विष्णुलोके महीयते। प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषां दिव्यायुधोर्जितसुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशां। प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपां। प्रातर्भजामि भजतामभिलाषादात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः। श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठेन्नरः। सर्वान् कामनावाप्नोति विष्णुलोके महीयते। प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषां दिव्यायुधोर्जितसुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशां। प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपां। प्रातर्भजामि भजतामभिलाषादात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः। श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठेन्नरः। सर्वान् कामनावाप्नोति। विष्णुलोके महीयते। प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभाम् सद्रत्नवन्मकरकुण्डलहारभूषां दिव्यायुधोर्जित सुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशां। प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपां। प्रातर्भजामि भजतामभिलाषादात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः। श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः। सर्वान् कामनावाप्नोति विष्णुलोके महीयते। प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषां दिव्यायुधोर्जित सुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशां। प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपां। प्रातर्भजामि भजतामभिलाषादात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः। श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः। सर्वान् कामनावाप्नोति विष्णुलोके महीयते। प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषां दिव्यायुधोर्जित सुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशां। प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपां। प्रातर्भजामि भजतामभिलाषादात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः। श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः। सर्वान् कामनावाप्नोति विष्णुलोके महीयते। प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभां। सद्रत्नवन्मकरकुण्डल हारभूषां दिव्यायुधोर्जित सुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशां। प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपां। प्रातर्भजामि भजतामभिलाषादात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः। श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः सर्वान् कामनावाप्नोति विष्णुलोके महीयते। प्रातस्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डल हारभूषां दिव्यायुधोर्जित सुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशां। प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपां। प्रातर्भजामि भजतामभिलाषादात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः। श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः सर्वान् कामनावाप्नोति विष्णुलोके महीयते। प्रातस्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डल हारभूषां दिव्यायुधोर्जित सुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशां। प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपां। प्रातर्भजामि भजतामभिलाषादात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः। श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः सर्वान् कामनावाप्नोति विष्णुलोके महीयते। प्रातस्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डल हारभूषां दिव्यायुधोर्जित सुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशां। प्रातर्नमामि महिषासुर चण्डमुण्ड शुम्भासुर प्रमुख दैत्य विनाश दक्षां ब्रह्मोन्द्र रुद्र मुनिमोहनशील लीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपाम्। प्रातर्भजामि भजतामभिलाषादात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः। श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठेन्नरः सर्वान् कामनावाप्नोति विष्णुलोके महीयते। प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषां दिव्यायुधोर्जित सुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशां। प्रातर्नमामि महिषासुर चण्डमुण्ड शुम्भासुर प्रमुख दैत्य विनाश दक्षां ब्रह्मोन्द्र रुद्र मुनिमोहनशील लीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपाम्। प्रातर्भजामि भजतामभिलाषादात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः। श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठेन्नरः सर्वान् कामनावाप्नोति विष्णुलोके महीयते। प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषां दिव्यायुधोर्जित सुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशां। प्रातर्नमामि महिषासुर चण्डमुण्ड शुम्भासुर प्रमुख दैत्य विनाश दक्षां ब्रह्मोन्द्र रुद्र मुनिमोहनशील लीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपाम्। प्रातर्भजामि भजतामभिलाषादात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः। श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठेन्नरः सर्वान् कामनावाप्नोति विष्णुलोके महीयते। प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषां दिव्यायुधोर्जित सुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशां। प्रातर्नमामि महिषासुर चण्डमुण्ड शुम्भासुर प्रमुख दैत्य विनाश दक्षां ब्रह्मोन्द्र रुद्र मुनिमोहनशील लीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपाम्। प्रातर्भजामि भजतामभिलाषा दात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः। श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः सर्वान् कामनावाप्नोति विष्णुलोके महीयते। प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषां दिव्यायुधोर्जितसुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशां। प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपां। प्रातर्भजामि भजतामभिलाषा दात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः। श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः सर्वान् कामनावाप्नोति विष्णुलोके महीयते। प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषां दिव्यायुधोर्जितसुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशां। प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपां। प्रातर्भजामि भजतामभिलाषा दात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः। श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः सर्वान् कामनावाप्नोति विष्णुलोके महीयते। प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषां दिव्यायुधोर्जितसुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशां। प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपां। प्रातर्भजामि भजतामभिलाषा दात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य। परस्य विष्णोः। श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठेन्नरः। सर्वान् कामनावाप्नोति विष्णुलोके महीयते। प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभाम् सद्रत्नवन्मकरकुण्डलहारभूषां दिव्यायुधोर्जित सुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशां। प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपां। प्रातर्भजामि भजतामभिलाषादात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः। श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठेन्नरः। सर्वान् कामनावाप्नोति विष्णुलोके महीयते। प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषां दिव्यायुधोर्जित सुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशां। प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपां। प्रातर्भजामि भजतामभिलाषादात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः। श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठेन्नरः। सर्वान् कामनावाप्नोति विष्णुलोके महीयते। प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषां दिव्यायुधोर्जित सुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशां। प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपां। प्रातर्भजामि भजतामभिलाषादात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः। श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठेन्नरः। सर्वान् कामनावाप्नोति विष्णुलोके महीयते। स्मरामि। शरदिन्दुकरोज्ज्वलाभाम् सद्रत्नवन्मकरकुण्डल हारभूषां दिव्यायुधोर्जित सुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशां प्रातर्नमामि। महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपां प्रातर्भजामि। भजतामभिलाषादात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः। श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः। सर्वान् कामनावाप्नोति विष्णुलोके महीयते। प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डल हारभूषां दिव्यायुधोर्जित सुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशां प्रातर्नमामि। महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपां प्रातर्भजामि। भजतामभिलाषादात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः। श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः। सर्वान् कामनावाप्नोति विष्णुलोके महीयते। स्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डल हारभूषां दिव्यायुधोर्जित सुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशां प्रातर्नमामि। महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपां प्रातर्भजामि। भजतामभिलाषादात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः। श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः। सर्वान् कामनावाप्नोति विष्णुलोके महीयते। स्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डल हारभूषां दिव्यायुधोर्जित सुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशां। प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपाम्। प्रातर्भजामि भजतामभिलाषादात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः। श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः। सर्वान् कामनावाप्नोति विष्णुलोके महीयते। प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषां दिव्यायुधोर्जितसुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशां। प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपाम्। प्रातर्भजामि भजतामभिलाषादात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः। श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः। सर्वान् कामनावाप्नोति विष्णुलोके महीयते। प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषां दिव्यायुधोर्जितसुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशां। प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपाम्। प्रातर्भजामि भजतामभिलाषादात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः। श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठे नरः। सर्वान् कामनावाप्नोति विष्णुलोके महीयते। प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषां दिव्यायुधोर्जितसुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशां। प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपाम्। प्रातर्भजामि भजतामभिलाषादात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः। श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठेन्नरः सर्वान् कामनावाप्नोति विष्णुलोके महीयते। प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषां दिव्यायुधोर्जितसुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशां। प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपाम्। प्रातर्भजामि भजतामभिलाषादात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः। श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठेन्नरः सर्वान् कामनावाप्नोति विष्णुलोके महीयते। प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषां दिव्यायुधोर्जितसुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशां। प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपाम्। प्रातर्भजामि भजतामभिलाषादात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः। श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठेन्नरः सर्वान् कामनावाप्नोति विष्णुलोके महीयते। प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषां दिव्यायुधोर्जितसुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशां। प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुर प्रमुखदैत्यविनाशदक्षां ब्रह्मोन्द्ररुद्र मुनिमोहनशीललीलां चण्डीं समस्तसूरमूर्तिम् अनेकरूपाम्। प्रातर्भजामि भजतामभिलाषादात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धन विमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः। श्लोकत्रयमिदं देव्याश्च चण्डिकाया पठेन्नरः। सर्व।